आदौ मुख्यवार्ताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रोक्तवती यत् गत 10 वर्षेषु स्वच्छताभियानम् एकं राष्ट्रव्याप्यभियानम् अभवदिति। प्रधानमन्त्री नरेन्द्रमोदी 3 दिवसीयायां संयुक्त राज्य अमेरिका देशस्य यात्रायां मासस्यास्य 21तः 23 दिनाङ्कपर्यन्तं गमिष्यति। सः चतुर्थे क्वाड सम्मेलने च भागं भजिष्यति। एनडीए इति राष्ट्रिय लोकतांत्रिक संघस्य तृतीये प्रशासने 100 दिवसात्मक शासनस्य पूर्तावधौ केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः अद्य घोषितवान् यत् प्रशासनम् अग्रिममासतः आकाशवाणी दूरदर्शनाभ्यां कृषि चौपालाख्यः कार्यक्रमः समारप्स्यतीति। अपि च अस्य वर्षस्य चाइना ओपन बैडमिंटन इति क्रीडा स्पर्धायां भारतीय क्रीडिकया मालविका बंसोड इत्यनया महिला एकलवर्गे क्रिस्टी गिल्मर इत्येषा क्रीडिका पराजिता। अथ वार्ताः विस्तरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रोक्तवती यत् गत 10 वर्षेषु स्वच्छताभियानम् एकं राष्ट्रव्याप्यभियानम् अभवदिति। राष्ट्रपतिः अद्य उज्जैननगरे सफाई मित्र सम्मेलन इति कार्यक्रमं सम्बोधयन्ती आसीत्। सा विषयेऽस्मिन् प्रसन्नतां प्रकटितवती यत् प्रदेशस्य अनेकानि नगराणि सफाई मित्र सुरक्षित नगर इति घोषितानि सन्ति। पिछले 10 वर्षों में स्वच्छता अभियान देशव्यापी जन आंदोलन बन गया है। इसके कारण व्यापक स्तर पर बदलाव हुए हैं। स्वच्छ भारत मिशन द्वारा हमारे देशवासियों में स्वच्छता के प्रति जागरूकता बढ़ी है तथा अभूतपूर्व व्यवहार परिवर्तन हुआ है। ये देखकर मुझे हार्दिक प्रसन्नता हो रही है। स्वच्छ भारत मिशन के तहत खुले में शौच से मुक्ति के लिए 11 करोड़ से अधिक शौचालय तथा लगभग 2.25 लाख सामुदायिक स्वच्छता परिसर बनाया गया है। राष्ट्रपतिवर्या उक्तवती यत् स्वच्छतया एव देशः स्वस्थः विकसितश्च भविष्यति। राष्ट्रपतिः अस्मिन् अवसरे उज्जैन इन्दौर नगरयोः मध्ये 6 पथात्मकस्य राजमार्गस्य निर्माणाय आभासीय माध्यमेन भूमिपूजनमपि कृतवती। प्रधानमन्त्री नरेन्द्रमोदी 3 दिवसीयायां संयुक्त राज्य अमेरिका देशस्य यात्रायां मासस्यास्य 21तः 23 दिनाङ्कपर्यन्तं गमिष्यति। अद्य नवदिल्ल्यां वार्ताहरान् सूचयन् विदेश सचिवः विक्रम मिस्त्री अवोचत् यत् अस्मिन् यात्रावधौ श्रीमोदी नैकेषु द्विपक्षीयेषु बहुपक्षीयेषु च विषयेषु चर्चां कुर्वन् विभिन्नैः वैदेशिक नेतृभिः हितधारकैश्च सह परामर्शं विधास्यति। तेनोक्तं यत् अवसरेऽस्मिन् श्रीमोदी कतिपयैः उद्योगिभिः सममपि मेलनं करिष्यति। श्रीमोदी 21 दिनाङ्के चतुर्थे क्वाड सम्मेलने च भागं भजिष्यति। एनडीए इति राष्ट्रिय लोकतांत्रिक संघस्य तृतीये प्रशासने 100 दिवसात्मक शासनस्य पूर्तावधौ केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः अद्य घोषितवान् यत् प्रशासनम् अग्रिममासतः आकाशवाणी दूरदर्शनाभ्यां कृषि चौपालाख्यः कार्यक्रमः समारप्स्यति। अनेन कार्यक्रमेण शोध प्रौद्योगिकादयः कृषिसम्बन्धिताः ज्ञानराशयः कृषकेभ्यः प्रदास्यन्ते। मन्त्रिणा सहैव हि निगदितं यत् राष्ट्रस्य कृषकेभ्यः कृषिकल्याणपरकानि नैकानि कार्याचरणानि अपि क्रियन्तेति। अवसरेऽस्मिन् केन्द्रीय गृहमन्त्रिणा अमितशाहेन शासनस्य 100 दिनानां पूर्तावधौ परिवर्तनकारिणाम् उपक्रमाणां श्रृङ्खला उद्घाटिता। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। चतुर्दिवसीयः वर्ल्ड फूड इंडिया इति विश्व खाद्य भारतमिति उत्सवः अद्यारभ्य नवदिल्ल्यां समारब्धः। खाद्य प्रसंस्करण उद्योग मन्त्रालयेन ख्यापितं यत् एतस्मिन् चतुर्दिवसीय कार्यक्रमे 90 देशाः 26 च राज्यानि केन्द्रशासित प्रदेशाः 18 केन्द्रीय मन्त्रालयाः च भागं गृह्णन्ति।
कार्यक्रमावधौ खाद्य प्रसंस्करण क्षेत्रे नवाचारस्य प्रौद्योगिक्याः स्थिरतायाश्च प्रमुखाभिसरणं भविष्यति। खाद्य अथ सार्वजनिक वितरण मंत्री प्रहलाद जोशी, खाद्य प्रसंस्करण उद्योग मंत्री चिराग पासवानः, खाद्य प्रसंस्करण राज्य उद्योग मंत्री रवनीत सिंह बिट्टुः च अस्य कार्यक्रमस्य उद्घाटनसत्रे भागं भजितवन्तः। अस्मिन् अवसरे दृश्य श्रव्य संदेश माध्यमेन प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् सर्वकारः खाद्यक्षेत्रे नवाचार स्थिरता सुरक्षाभ्यः वैश्विक मानक स्थापनाय प्रतिबद्धः अस्ति। श्रीमोदिना प्रोक्तं यत् सर्वकारः नवोन्मेषी नीतिकेन्द्रित कार्यान्वयनेन सह कृषकाणां समर्थनं करोति। अस्मिन् अवसरे भाषमाणः खाद्य प्रसंस्करण उद्योग मन्त्री चिराग पासवानः प्रोक्तवान् यत् खाद्य प्रसंस्करण उद्योगः भारतस्य अर्थव्यवस्थायां विकासे च महत्वपूर्णं योगदानं ददातीति। मार्ग परिवहन राजमार्ग मन्त्री नितिन गडकरी अद्य अवदत् यत् हाइड्रोजन इत्यस्य उपयोगेन आगामिषु वर्षेषु प्रायः 12 लक्षं कोटि रूप्यकाणां जीवाश्म ईंधनस्य आयातं प्रायः 4 लक्षं कोटि रूप्यकाणां यावत् न्यूनीकर्तुं सर्वकारस्य लक्ष्यम् अस्तीति। देहलीनगरे एकस्मिन् कार्यक्रमे मन्त्री अवदत् यत् सर्वकारः मिरॉय इति कार्यानस्य परियोजनायां प्रगतिं कुर्वन् अस्ति, यत्र हाइड्रोजन इतीदम् अपशिष्टेभ्यः उत्पन्नं वाष्पतत्त्वम् ईंधनरूपेण उपयुज्यते। सः इत्यपि अवदत् यत् जैवतन्त्रज्ञानस्य उपयोगेन हाइड्रोजन इत्यस्य उत्पादनं न्यूनमूल्येषु कर्तुं शक्यते, तथा च भारतं ऊर्जा निर्यातक राष्ट्रं कर्तुं $1 प्रति किलोग्राम मूल्येन हाइड्रोजन इत्यस्य उत्पादनस्य लक्ष्यं च स्वीकुर्वदस्तीति। पश्चिम बंगाल प्रान्तस्य दक्षिणस्थानां जनपदानां नैकेषु स्थलेषु जलाप्लावस्य स्थितिः संजातास्ति। नैकेभ्यः जलबन्धेभ्यः अत्यधिकमात्रायां जलमोचनं क्रियते। येन हावड़ायाः अनेकानि क्षेत्राणि, मेदिनीपुर जनपदस्य पूर्वपश्चिमभागौ हुगली बंकुरा पूर्वी वर्धमान क्षेत्रं, बीरभूम जनपदादयः जलाप्लाविताः सन्ति। राज्यप्रशासनं जनान् सुरक्षितस्थानं प्रति प्रापणाय सर्वविधयत्नं कुरुते। राष्ट्रीय आपदुद्धारबलस्य नैकानि दलानि हावड़ा, हुगली, पूर्वपश्चिम मिदनापुर जनपदेषु नियुक्तानि सन्ति। मुख्यमंत्री ममता बनर्जी प्रभावितक्षेत्राणां पर्यवेक्षणं ह्यः अकरोत्। उक्तवती च सा यत् जलाप्लावनमिदं प्राकृतिकं नास्ति। सा दामोदर बेली कार्पोरेशन इत्यस्य भर्त्सना च कृतवती। ह्यः प्रथमचरणीय मतदानानन्तरं जम्मूकश्मीरे द्वितीयचरणीय विधानसभा निर्वाचनस्य प्रचाराभियानं द्रुततां भजते। अद्य अपराह्णे श्रीनगरे प्रधानमन्त्री नरेन्द्र मोदी निर्वाचनसभां सम्बोधितवान्। सः अवदत् यत् अद्य जम्मूकश्मीरस्य जनाः भारतस्य लोकतन्त्रं कथं सुदृढं कुर्वन्तीति विश्वः पश्यति। केन्द्रशासितप्रदेशस्य जनेभ्यः ह्यः प्रथमचरणीय मतदाने सोत्साहं भागग्रहणाय प्रधानमन्त्रिणा वर्धापनानि वितरितानि। विधानसभा निर्वाचनस्य प्रथमे चरणे प्रायशः 61% यावत् मतदानं समनुष्ठितमासीत्। अद्य नेपालदेशः संविधानदिवसं परिपालयति। उत्सवस्य आयोजनं काठमाण्डू नगरस्य तुण्डी खेल क्षेत्रे भवति, यत्र नेपालदेशस्य राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री, अन्ये च गणमान्यजनाः उपस्थिताः आसन्। अवसरेऽस्मिन् राष्ट्रपतिः रामचरण पौडेलः उक्तवान् यत् नेपालदेशस्य संविधानेन जातीयदृष्ट्या, धार्मिकदृष्ट्या, सांस्कृतिक भौगोलिकदृष्ट्या च विविधप्रकारकं नेपाली समाजं व्यापक राष्ट्रिय एकतायाः सूत्रे अनुस्यूतमस्तीति। सहैव हि केन्द्रीकृतेन एकात्मक शासनप्रणाल्या च सर्वविध भेदभावनाः, उत्पीडनानि च शमितानि सन्ति। नेपालस्य प्रधानमन्त्री कृष्णप्रसाद शर्मा ओली उक्तवान् यत् संविधानेन सुनिश्चित स्वतन्त्रतायाः उपयोगेन च नेपालस्य भविष्यं सुरक्षितव्यमिति। अन्ते क्रीडावार्तायाम् अस्य वर्षस्य चाइना ओपन बैडमिण्टन इति क्रीडास्पर्धा मालिकायां बन्सोड इत्यनया महिला एकलवर्गे विश्वस्य शीर्षक्रमे 25 स्थानधात्री क्रीडिका पराजिता इति वार्ताः।